श्रीगुरुभ्यो नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। इदानीं तर्कभाषायां नवमी कक्ष्या षड्विधसन्निकर्षनिरूपणम्। प्रत्यक्ष ज्ञान उत्पत्तौ इंद्रियार्थ सन्निकर्षः करणमित्युक्तम्। इंद्रियं चक्षुरादि, अर्थः उपरि पुरतः वर्तमान पदार्थः, तेन सह चक्षुषः सम्बन्धः, एवञ्च सन्निकर्षः सम्बन्धः। स च सम्बन्धः षड्विधः वर्तते। वस्तुतः सम्बन्धः द्विविधः, संयोगः समवायः। संयोग इति तात्कालिकः सम्बन्धः, समवाय इति नित्यसम्बन्धः इत्युक्तम्। संयोगसम्बन्धः यत्र वर्तते स पदार्थः संयुक्तः इत्युच्यते। समवायसम्बन्धः यस्मिन् वर्तते स पदार्थः समवेतः इत्युच्यते। इदानीं संयोगः समवायः इति सम्बन्धद्वयं स्वीकृत्य षड्विधाः सम्बन्धाः परम्परया अतिरिक्तचत्वारः सम्बन्धाः निरूपयितुं शक्यन्ते। कथम् इत्युक्ते, प्रथमं कश्चन पदार्थः चक्षुस्संयोगेन गृह्यते। गृह्यमाणे तस्मिन् पदार्थे संयुक्तत्वं वर्तते। तत्र समवायेन अन्यः पदार्थः भवति। तस्य ग्रहणावसरे संयुक्तसमवायः सम्बन्धः। केवलं वस्तुग्रहणे संयोगः सन्निकर्षः। संयोगद्वारा गृहीते पदार्थे इत्युक्ते चक्षुस्संयुक्ते पदार्थे वर्तमानस्य धर्मस्य जातेः ग्रहणावसरे सा जातिः तस्मिन् धर्मिणि समवायेन भवति इति कृत्वा संयुक्ते समवायः इति संयुक्तसमवायसन्निकर्षः स्वीकर्तव्यः। अनन्तरं पुनः तत्र अन्यपदार्थः समवायेन भवति चेत् तस्य ग्रहणे संयुक्तसमवेतसमवायः। कथमित्युक्ते, कश्चन पदार्थः संयोगेन गृह्यते। संयोगेन गृह्यमाणे पदार्थे समवायेन कश्चन धर्मः भवति। तत्र अन्यो धर्मः समवायेन भवति। कथमित्युक्ते, घटः चक्षुस्संयोगेन गृह्यते इत्युक्ते तत्र संयोगः सन्निकर्षः। संयुक्तो घटः। घटे रूपं भवति, नीलमिति रूपं भवति। तस्य गुणत्वात् घटस्य द्रव्यत्वात् उभयोः सन्निकर्षः सम्बन्धः समवायः। अतः इदानीं चक्षुस्संयुक्ते घटे रूपं समवेतं। तत्र रूपे रूपत्वमिति जातिर्भवति। रूपाणि अनेकानि भवन्ति, नीलरूपमिति, रक्तरूपमिति, श्वेतरूपमिति। अतः बहुषु रूपेषु वर्तमानधर्मः रूपत्वं जातिः। तस्य ग्रहणार्थं रूपत्वस्य जातेः रूपे समवायसम्बन्धेन वर्तमानत्वात् पुनः अन्यः कश्चन समवायसम्बन्धः। संयोगः, समवायः, पुनः समवायः, तदा संयुक्तसमवेतसमवायः इति सन्निकर्षो भवति। एवं रीत्या परम्परा सम्बन्धाः अपि सन्निकर्षत्वेन गृह्यन्ते इति षण्णां सम्बन्धानाम् अत्र सन्निकर्षत्वेन निरूपणं क्रियते। ग्रन्थं पठामः। इन्द्रियार्थयोस्तु यः सन्निकर्षः साक्षात्कारी प्रमाहेतुः सः षड्विधः वर्तते। तद्यथा संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः, समवायः, समवेतसमवायः,
विशेषणविशेष्यभावश्च इति प्रथमः सन्निकर्षः संयोगः, द्वितीयः सन्निकर्षः संयुक्तसमवायः, तृतीयः सन्निकर्षः संयुक्तसमवेतसमवायः, चतुर्थः समवायः, पंचमः समवेतसमवायः, षष्ठः विशेषणविशेष्यभावः इति सन्निकर्षः षड्विधः वर्तते। कुत्र कुत्र कः कः सन्निकर्षः भवति, एतादृशपरम्परा सन्निकर्षेण अथवा साक्षात् सन्निकर्षेण वा कीदृशज्ञानम् उत्पद्यते इति उदाहरणं पश्यामः। तत्र यदा चक्षुषा घटविषयं ज्ञानं जन्यते तदा चक्षुः इन्द्रियं घटो अर्थः अनयोः सन्निकर्षः संयोगः स एव अयुतसिद्ध्यभावात्। यो अर्थः पृथक् कर्तुं शक्यः सः युतसिद्धिः, यो अर्थः अन्यस्मात् विभक्तुं न शक्यते, पृथक् कर्तुं न शक्यते, तस्य अयुतसिद्धिः इति नाम। युतसिद्धिधर्माणां विभागः कर्तुं शक्यते। चक्षुः इन्द्रियमस्ति, घटः अर्थः अस्ति। घटः सर्वथा चक्षुषा न सम्बध्यते, न वा चक्षुः सर्वदा घटेन सम्बध्यते। कदाचित् घटं पश्यति चक्षुः, कदाचित् पटं पश्यति, कदाचित् कुड्यं पश्यति। एवं रीत्या एकैकस्य सम्बन्धः भवति, विभागोऽपि भवति। अतः चक्षुः घटः इति द्वयं युतसिद्धधर्मौ पृथक् कर्तुं शक्येते। तत्र सन्निकर्षः संयोगः भवति। यत्र विभक्तुं न शक्यते तत्र अयुतसिद्धत्वं भवति। अयुतसिद्धयोः पदार्थयोः अविभाज्ययोः पदार्थयोः सम्बन्धः समवायः भवति। इदानीं चक्षुः इन्द्रियं घटः अर्थः तयोः सन्निकर्षः संयोगः। संयोगसम्बन्धेन चक्षुषा घटो गृह्यते इत्यर्थः। तस्य किं वक्तव्यं, चक्षुस्संयुक्तः घटः इति वक्तव्यम्। अनन्तरं द्वितीयम्, एवमेव मनसा अवान्तरेण इन्द्रियेण यदा आत्मविषयकं ज्ञानं जन्यते अहम् इति, तदा मनः इन्द्रियम् आत्मा अर्थः अनयोः सन्निकर्षः संयोगः। आत्मा इति वर्तते, अहम् इति ज्ञानम् आत्मविषयकं भवति। तर्हि चक्षुः बहिर्वर्तमानघटादिकं पश्यति, घटविषयकप्रत्यक्षं जायते। अहमपि अस्मि किल कश्चन पदार्थः, अतः अहम् इति ज्ञानं कथं जायते? चक्षुरिन्द्रियं बाह्यविषयानेव प्रकाशयति, आन्तरो विषयः अहम् इति। तस्य किं प्रकाशकम् इन्द्रियम् इत्युक्ते मनः। आत्मा मनसा संयुज्यते, तदा आत्ममनस्संयोगः जायते। तेन कीदृशं ज्ञानं भवति? अहम् इति ज्ञानं भवति। तादृश अहं प्रत्ययस्य आत्मा अर्थः मनः इन्द्रियम् अहम् इति ज्ञानम्। अनयोः सन्निकर्षः संयोग एव भवति। एवञ्च अयं घटः इति ज्ञानेपि संयोगः सन्निकर्षः, अहम् इति ज्ञानेपि संयोगः सन्निकर्षः। एकः बाह्यविषयकज्ञानम्, एकम् अन्यत् आन्तरं ज्ञानं। घटः इत्येतत् बाह्यविषयकं ज्ञानम्, अहम् इत्येतत् आन्तरं ज्ञानम्। उभयत्रापि इन्द्रियसन्निकर्षः संयोग एव। अनन्तरं कदा पुनः संयुक्तसमवायः सन्निकर्षः? यदा चक्षुषा घटगतरूपादि गृह्यते। घटे श्यामं रूपम् अस्ति इति, तदा चक्षुः इन्द्रियं घटरूपम् अर्थः, घटगतरूपम् अर्थः। तस्य चक्षुः इन्द्रियं
तस्य चक्षुषः इन्द्रियेण सह चक्षुषा सन्निकर्षः यदा भवति तदा घटे रूपम् इति ज्ञानं जायते। अनयोः सन्निकर्षः कः इत्युक्ते संयुक्तसमवायः सन्निकर्षः। कथं? प्रथमं चक्षुषा घटः गृह्यते, अनन्तरं घटे वर्तमानरूपं समवायसम्बन्धेन भवति इति कृत्वा तत् संयुक्तसमवायसन्निकर्षेण गृह्यते। चक्षुस्संयुक्तो घटः, तत्र समवायसम्बन्धेन रूपं वर्तते। यतः रूपस्य गुणत्वात् घटस्य द्रव्यत्वात् द्रव्यगुणयोः समवायात् आहत्य संयुक्तसमवायः सन्निकर्षः। चक्षुस्संयुक्ते घटे रूपस्य समवायात् एवं मनसा आत्मसमवेते सुखादौ गृह्यमाणे अयमेव सन्निकर्षः। आत्मा इत्येतत् मनस्सन्निकर्षेण जायते संयोगेन, अनन्तरम् आत्मनि सुखं ज्ञानम् इत्यादिकं सर्वं गुणरूपं गुणभूतं समवायसम्बन्धेन वर्तते। अतः मनस्संयुक्ते आत्मनि समवायसम्बन्धेन वर्तमानस्य सुखस्य ग्रहणम् अहं सुखी इति ज्ञाने संयुक्तसमवायः सन्निकर्षः। घटे रूपम् इति ज्ञाने संयुक्तसमवायसन्निकर्षः बाह्यः, अहं सुखी इत्यादिषु संयुक्तसमवायः आन्तरः सन्निकर्षः। अनन्तरं घटगतपरिमाणादिग्रहे चतुष्टयसन्निकर्षोऽपि अधिकं कारणमित्युच्यते। सत्यपि संयुक्तसमवाये तदभावे दूरे परिमाणादि अग्रहणात् चतुष्टयसन्निकर्षो यथा इंद्रिय अवयवैः अर्थावयवाः गृह्यन्ते। इंद्रियावयव अर्थावयविनौ इंद्रिय अवयव अर्थावयविनः अनयोः सन्निकर्षः प्रथमम्। इंद्रियावयव अर्थावयविनां सन्निकर्षो भवति। अनन्तरं तत्तद् वस्तुतः इन्द्रियमेतत् सूक्ष्मम् इत्युच्यते, परम् इन्द्रिय अवयवाः इत्युच्यन्ते। इन्द्रियस्य नित्यत्वम् उच्यते, नित्यस्य विभागो न भवति, तत्र अवयवाः न भवन्ति। तथापि केचन दार्शनिकाः इन्द्रियस्यापि अवयवा वर्तन्ते इति स्वीकृत्य इदं वचनं वदन्ति। भवतु। कदा पुनः संयुक्तसमवेतसमवायसन्निकर्षः इति? तृतीयः संयुक्तसमवेतसमवायः। इदानीं घटः इत्यत्र संयोगसन्निकर्षः, घटे वर्तमानरूपम् इत्युक्ते संयुक्तसमवायसन्निकर्षः, रूपे वर्तमानजातिः रूपत्वं तत्र संयुक्तसमवेतसमवायसन्निकर्षः। कथमित्युक्ते यथा चक्षुषा घटरूपसमवेतं रूपत्वादिक सामान्यं गृह्यते, तदा चक्षुरिन्द्रियं रूपत्वादि सामान्यं, चक्षुः इन्द्रियं रूपत्वादि सामान्यम् अर्थः, अनयोः सम्बन्धः भवति। कः सः सन्निकर्षः इत्युक्ते संयुक्तसमवेतसमवायः। यतः चक्षुस्संयुक्ते घटे रूपं समवेतं, तत्र रूपत्वं समवायेन वर्तते इति कृत्वा। अनन्तरं चतुर्थसन्निकर्षः समवायः। कदा पुनः समवायसन्निकर्षः इत्युक्ते यदा श्रोत्रेन्द्रियेण शब्दो गृह्यते तदा श्रोत्रम् इन्द्रियं, शब्दः अर्थः, अनयोः सन्निकर्षः समवायः। श्रोत्रमित्येतत् द्रव्यं, शब्द इत्येतत् गुणः, गुणगुणिनोः समवायः। अतः अस्माभिः श्रोत्रे शब्दो अस्ति, सः गृह्यते इत्युक्ते सन्निकर्षः समवायः। श्रोत्रस्य आकाशात्मकत्वात् शब्दस्य च आकाशगुणत्वात् गुणगुणिनोः समवायात्। अयम् अंशः अवगत एव। अनन्तरं समवेतसमवायः। कदा पुनः समवेतसमवायसन्निकर्षः? यदा शब्दसमवेत
शब्दत्वादि सामान्यं श्रोत्रेन्द्रियेण गृह्यते तदा श्रोत्रम् इन्द्रियं शब्दत्वादि सामान्यम् अर्थः शब्दे वर्तमान शब्दत्वम् इदानीम् अर्थत्वेन गृह्यते पदार्थत्वेन शब्दस्य श्रोत्रस्य नास्ति आकाशस्य द्रव्यस्य श्रोत्ररूप आकाशस्य शब्दगतधर्मस्य शब्दत्वजातेः इदानीं सन्निकर्षः सम्बन्धः भवति कः इत्युक्ते समवेतसमवायः श्रोत्रे शब्दः समवायसम्बन्धेन वर्तते इति कृत्वा समवेतं तत्र जातिः शब्दत्वं समवायसम्बन्धेन वर्तते इति कृत्वा समवेतसमवायः सन्निकर्षः अनन्तरम् अन्तिमः सन्निकर्षः विशेष्यविशेषणभावः अयमपि इन्द्रियार्थसन्निकर्षो भवति अत्र किम् इन्द्रियं कः सन्निकर्षः इत्युक्ते यदा चक्षुषा भूतले घटाभावः गृह्यते इह भूतले घटो नास्ति इत्यत्र विशेष्यविशेषणभावः सन्निकर्षः सम्बन्धः भवति तत्र चक्षुषा इदं भूतलम् इति सम्बध्यते चक्षुस्संयुक्तं संयोगसम्बन्धेन चक्षुषा भूतलं गृह्यते तस्मिन् भूतले घटः अस्ति चेत् पुनः संयुक्ते संयोगसम्बन्धेन वर्तमानं परम् अत्र भूतले घटो नास्ति इत्युक्ते घटाभावः वर्तते पूर्वं भूतले घटो अस्ति चेत् घटवद्भूतलम् इति ज्ञानम् इदानीं घटो नास्ति इत्युक्ते घटाभाववत् भूतलम् इति ज्ञानम् अत्र भूतलमिति विशेष्यं घटाभावः विशेषणम् अतः विशेष्यविशेषणभावसम्बन्धेन भूतलं घटाभाववत् इति ज्ञानं जायते यदा चक्षुषा संयुक्ते भूतले घटादि अभावः गृह्यते इह भूतले घटो नास्ति इति तदा विशेष्यविशेषणभावः सम्बन्धः तदा चक्षुस्संयुक्तस्य भूतलस्य घटाद्यभावः विशेषणं यदा च मनस्संयुक्ते आत्मनि सुखाद्यभावः गृह्यते मम सुखं नास्ति इति कश्चन वदति चेत् तत्र मनस्संयुक्तः आत्मा आत्मनि सुखं नास्ति आत्मा सुखाभाववान् इत्यत्र आत्मा विशेष्यं सुखाभावः विशेषणम् उभयोः सम्बन्धः विशेष्यविशेषणभावः तदा मनस्संयुक्तस्य आत्मनः सुखाद्यभावः विशेषणं यदा श्रोत्रसमवेते गकारे घत्वाभावः गृह्यते घत्वरहितो गकारः इति तदा श्रोत्रसमवेतस्य गकारस्य घत्वाभावः विशेषणम् एवं रीत्या अभावप्रत्यक्षे विशेष्यविशेषभावः सन्निकर्षः इति अस्माभिः षड्विधः सन्निकर्षः अत्र निरूप्यते तदेव संक्षेपतः पञ्चविध सम्बन्ध अन्यतर सम्बद्ध विशेष्यविशेषणभावरूप लक्षणेन इन्द्रियार्थसन्निकर्षेण अभावः इन्द्रियेण गृह्यते सामान्यतः पुरतः वर्तमानपदार्थः एव घटः इन्द्रियेण गृह्यते अयं घटः इति अत्र घटो नास्ति चेत् अविद्यमानः घटः कथम् इन्द्रियेण गृह्यते इत्युक्ते घटो अत्र घटः अविद्यमानः इत्युक्ते तत्रापि विद्यमानः कश्चन पदार्थः घटाभावः इति तमेव घटाभावं चक्षुः गृह्णाति कथम् इत्युक्ते येनेन्द्रियेण या व्यक्तिर्गृह्यते तेनेन्द्रियेण तन्निष्ठा जातिः तदभावस्य गृह्यते इति नियमः अस्माभिरङ्गीक्रियते चक्षुरिन्द्रियेण घटो गृह्यते घटो नास्ति इति कथं ग्राह्यम् इत्युक्ते तेनैव चक्षुरिन्द्रियेण ग्राह्यं वयमपि वदामः अत्र प्रकोष्ठे रामो अस्ति वा न वा दृष्ट्वा वदतु इत्युक्ते रामो अस्ति चेत् रामः अस्ति इति दृष्ट्वा उच्यते रामो नास्ति चेत् कथं दृष्ट्वा उच्यते इत्युक्ते रामो नास्ति इत्येव दृश्यते रामाभावः दृश्यते तद्वत् घटाभावादयः भूतले
विशेष्य विशेषणभावसम्बन्धेन गृह्यन्ते इति षोडसन्निकर्षः निरूप्यते। एवं समवायोऽपि चक्षुस्सम्बद्ध तन्तोः विशेषणभूताः पटसमवायादयः समवायः गृह्यते इति तन्तुषु पटसमवायः। एवं रीत्या अस्माभिः बहवः प्रकल्पाः उदाहरणानि अन्यानि अपि स्वीकर्तुं शक्यन्ते। तदेवं षोडसन्निकर्षः वर्णितः। तेषां षण्णाम् एकत्र संग्रहः क्रियते श्लोके। अत्र अक्षजा प्रमितिः द्वेधा सविकल्प अविकल्पका। अक्षं नाम इन्द्रियम्, अक्षजा इन्द्रियजन्या प्रमितिः ज्ञानं प्रमा द्विधा वर्तते। सविकल्पका अविकल्पका इति, सविकल्पकप्रत्यक्षं निर्विकल्पकप्रत्यक्षम् इति। तत्र करणं त्रिविधं तस्य करणं त्रिविधम्, इन्द्रियम्, इन्द्रियार्थसन्निकर्षः, ज्ञानम् इति त्रयमपि करणं भवति। तत्र सन्निकर्षस्तु षड्विधा। सन्निकर्षः सम्बन्धः षड्विधा षोडा वर्तते। पट तन्नील नीलत्व शब्द शब्दत्वजातयः अभाव समवायौ च ग्राह्याः सम्बन्धषट्कतः। षड्भिः सम्बन्धैः सन्निकर्षैः के विषयाः गृह्यन्ते इत्युक्ते पटः इति ज्ञानं संयोगेन गृह्यते। पटगतनीलरूपं संयुक्तसमवायेन गृह्यते। पटगतनीलरूपगतनीलत्वजातिः संयुक्तसमवेतसमवायत्वेन गृह्यते। एवं शब्दः आकाशे समवायेन गृह्यते। शब्दे शब्दत्वजातिः समवेतसमवायेन गृह्यते। अनन्तरं भूतले घटो नास्ति इत्यत्र घटाभावज्ञानं विशेष्य विशेषणभावसन्निकर्षेण भवति इति। एवं रीत्या षोडसन्निकर्षः षड्विधः सन्निकर्षः अत्र श्लोकरूपेण निरूपितः। अक्षजा प्रमितिर्द्वेधा सविकल्प अविकल्पका करणं त्रिविधं तस्याः सन्निकर्षस्तु षड्विधः। पट तन्नील नीलत्व शब्द शब्दत्व जातयः अभाव समवायौ च ग्राह्याः सम्बन्धषट्कतः इति सविकल्पकप्रत्यक्षनिरूपणम् इति शम्। श्रीगुरुभ्यो नमः।